अनीसि अनुभवामि यदा तर्हि पश्यतु इदानीम् उपमान उपमेययोः सामान्यधर्मः भवति। तर्हि अत्र सामान्यधर्मः अस्ति, तत्र अध्ययनगतश्रेष्ठता च। तर्हि तत्र तदेव उक्तम् इदानीं यत् सामान्यं किं भवति आश्रितं तस्य अध्ययनात् श्रेष्ठरूपतायाः तत्र किञ्चित् अस्माभिः तत्र अध्याहार्यं करणीयं भवति। तर्हि उपमानोपमेययोः यत् सामान्यम् उपमानविषये अनन्तरम् उपमेयविषये च यत् सामान्यं भवति सामान्यम् आश्रितं वर्तते वर्तते इति तत्र अध्याहारः करणीयः। उपमानोपमेययोः यत् सामान्यम् आश्रितं वर्तते तस्य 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 इत्युक्ते तत्र इदानीम् उदाहरणं पश्यामः चेत् क्षत्रियस्य अध्ययनात् श्रेष्ठरूपतायाः च अन्यः ततः भिन्नः, अर्थात् तत्र उक्तमस्ति क्षत्रियस्य अध्ययनं क्षत्रियस्य अध्ययनस्य श्रेष्ठता च तद्विहाय पंचमी विभक्ति तद्विहाय अर्थात् श्रेष्ठता धर्म अन्यः धर्म व्यतीते तस्य तस्य उपमाने तस्य उपमातु कश्चन अन्यः व्यतिरिच्यते। उपमाने कश्चन अन्यः धर्मः व्यतिरिच्यते। ब्राह्मणः तत्र उक्तं नास्ति क्षत्रियस्य अध्ययनं क्षत्रियस्य अध्ययनस्य श्रेष्ठता इति तु अर्थः जातः उपमेयस्य, परन्तु तेन सह अनुच्चारितस्य ब्राह्मण अध्ययनस्य श्रेष्ठता व्यतिरिच्यते। व्यतिरिच्यते इत्युक्ते व्यक्तरूपेण स्पष्टरूपेण भासते इत्यर्थः। भासते इत्यर्थः स्पष्टरूपेण भासते इत्यर्थः इति आशयः। तर्हि एवमस्ति तत्र ब्राह्मणस्य अध्ययनस्य श्रेष्ठता अनुच्चारितमस्ति। अनुच्चारितमस्ति चेदपि बोधप्रक्रियायां अर्थः सः अर्थः तु बुद्धौ स्फुरत्येव। अनुच्चारितः अस्ति चेदपि ब्राह्मणस्य अध्ययनस्य श्रेष्ठता च एतेन सह बुद्धौ भागभाग् भवति। तद्वत् लक्ष्यस्थ अग्निशब्दः शास्त्र प्रक्रियायां भागभाग् न भवति, तत्रत्य एतत् भागभाग् भवति इति। अर्थात् तत्र यदा एकनिमेषः धर्म व्यतिरिच्यते तत्र इत्युक्ते किं नाम वयं तत्र ब्राह्मण एवं यदि एवं वयं पश्यामः तस्मात् व्यतिरिच्य तस्य आशयः नाम एवमस्ति सूत्रे यः अग्निशब्दः तस्मात् प्रत्ययः न भवति तस्य कारणं परतन्त्रत्वमस्ति। आग्नेय शब्दः यत्र भवति तस्मात् यदि एवमस्ति सामान्य उपमानोपमेययोः
यत् सामान्यम् आश्रितं वर्तते तस्य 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 अन्यः तस्य तस्य उपमानेषु अन्यः कश्चन धर्मः व्यतिरिच्यते इति उक्तम्। तर्हि अत्र भवतः एतद् वक्तुं न शक्नुवन्ति। कथं वक्तुं न शक्नुवन्ति? सूत्रस्थ अग्निशब्दः लक्ष्यस्थ अग्निशब्दः सूत्रस्थ उच्चारितः लक्ष्यस्थ अग्निशब्दः अनुच्चारितः ततः कथं भवति इति अनुच्चारितास्मात् कथं भवति इति प्रश्नः। तर्हि पुनः लक्ष्यस्थ अग्निशब्दः भी एकया दृष्ट्या तस्य उच्चारणं न जातमस्ति। तर्हि पुनः ततः तस्मात् प्रक्रिया भवेत्, ततः शास्त्राणाम् आगमय तस्य शब्दस्य उच्चारणं करणीयम्। एक अनवस्था दोषम् आचार्यः अत्र दर्शयति। अनवस्था नाम किमस्ति? परतन्त्रः लक्ष्यं बोधयति, परन्तु लक्ष्ये उच्चारितः शब्दः अपि परतन्त्रः अस्ति एकया दृष्ट्या। लक्ष्ये यः अग्निशब्दः भवति सोऽपि परतन्त्रः अस्ति। सोऽपि शब्दः अग्निपदार्थं दर्शयति। तदपि अस्ति खलु। फस्ट् वन् अग्निशब्दः सूत्रस्थः परतन्त्रं, कारणं लक्ष्यस्थ अग्निशब्दं बोधयति। प्रथमः विषयः समाप्तः। द्वितीयः विषयः लक्ष्यस्थ अग्निशब्दः एकया दृष्ट्या लक्ष्ये आग्ने शब्दे वर्तमानः अग्निशब्दः सोऽपि एकया दृष्ट्या अपरम् अर्थं बोधयति खलु, अग्निपदार्थं बोधयति। तर्हि सोऽपि परतन्त्रः। एवं पश्यामः चेत् 1 2 3 4 इति एकैकं तत्र किं भवति? परतन्त्रः भवति। तेन किं भवति? अनवस्था इति दोषः भवति। फस्ट् वन् परतन्त्रं, लक्ष्यस्थ अग्निशब्दः अपि परतन्त्रः भवति, कारणं तस्यापि अन्य अर्थबोधकत्वम् अस्ति। पुनः सोऽपि कदाचित् एवं भवति, तर्हि अनवस्था भवति। अनवस्था भवति इति कृत्वा तत्र सूत्रे उच्यमानः वाचकः लक्ष्यस्य वाच्यस्य अग्निशब्दस्यैव एतद् भवति। तर्हि एवं विशिष्ट्यम् अर्थं तत्र बोधयति। तद् दर्शयितुम् आचार्यः अत्र ब्राह्मणवद् अधीते क्षत्रियः इति उदाहरणम् अत्र प्रतिपादितवान्। क्षत्रिय ब्राह्मणवद् अधीते क्षत्रियः इति कारणं तत्र यदि समानता अस्ति तत्र क्षत्रियस्य अध्ययनस्य श्रेष्ठता एतत् सर्वम् उक्तं। तथापि अनुच्चारितस्य तत्र किम् अस्ति? अनुच्चारितस्य ब्राह्मण अध्ययनस्य ब्राह्मण एतस्य च किञ्चित् बोधः जायते इति कृत्वा तत्र एक गुणविशेषः स्पष्टरूपेण तत्र भासते। तेन तत्र अर्थादेव अर्थात् सूत्रस्थ शब्दं त्यक्त्वा अर्थप्रत्यायकत्वम् अस्ति इति कृत्वा यः लक्ष्यस्थ अग्निशब्दात् प्रत्ययाः भवन्ति इति आचार्यः अत्र पुनरेकवारं तदेव तत्र इतोपि बोधयति। एतत् किञ्चित् पूर्वोक्त अर्थः एव किञ्चित् इतोपि विवरणं कृतं, प्रपञ्चः कृतः इति शास्त्रस्य प्रपञ्चेशः पूर्व सारांशरूपेण उक्तः विषयः इदानीम् इतोपि किञ्चित् विस्तरेण प्रतिपादितवान् इति आशयः। तर्हि सा उपमानोपमेययोः यत् सामान्यम् उपमानोपमेययोः यत् सामान्यम् आश्रितं वर्तते यत् सामान्यम् आश्रितं वर्तते तस्य तस्य उपमानेषु अन्यः कश्चन धर्मः, कश्चन इति योजनीयम्, अन्यः कश्चन धर्मः
व्यतिरिच्यते उपमान अथवा एवमपि कर्तुं शक्यते तस्य तस्य अन्यः कश्चन धर्मः उपमानेषु व्यतिरिच्यते उपमानेषु व्यतिरिच्यते उपमानेषु व्यतिरिच्यते इत्यर्थः उपमानेषु व्यतिरिच्यते अस्तु तर्हि पश्यामि कारिकां पठामः सामान्यमाश्रितं यद्यत् उपमेययोः उपमानोपमेययोः तस्य तस्योपमानेषु धर्मोऽन्यो व्यतिरिच्यते अग्रिमा कारिका किञ्चित् तस्य अवतारिका अपि किञ्चित् दीर्घः अस्ति तर्हि अहं पश्यामि अहम् इदानीम् अत्र इदानीं स्थगयामि मया भोजनार्थमपि गन्तव्यं भवति इदानीं तेन इदानीं वयम् अत्र तिष्ठामः